मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीदञ्च मे रयश्च मातञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे दीवादुश्च मे दीर्घायुक्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूदाच मे सुदिनञ्च मे। ओम नमो भगवते रुद्राय ओम चण्डीश्वराय नमः। निर्माल्यं विसृज्य ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवभूतोदैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दैशस्यवदः शिवं भगवते नमः। शिवे नमजसा त्वाग्रेशास्यावधामसि सर्वविद्यगदयक्ष्मको समनासदो अध्यबोधदति भक्ता प्रथमो देव्या विलगो अहेगस्य सर्वाञ्जं भयं सर्वाश्च यातु धान्यः भव्यस्ताम्रो अरुणबुधपप्रुस्तु मङ्गलः ये देवागो रुद्रा अभिलो दिक्षश्रुता सहस्रतो मयिषा कुम्भेण ईमहे सरस्वती नीलग्रीवो विलोहितः इदैनं गोपादृशन्नदृशन्नुदहार्यः विश्वा भूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोये अस्य तत्त्वानो हन्देभ्यो करन्नमः प्रमञ्च धन्वनस्तवभयोरात्मयोर्याम् यास्यते हस्तैषवः परादा भगवो बपा भवदत्यतमस्तको सहस्राक्षजरेषु ते विधेयधल्यानां मुगा शिवो नः सुमनाभा विद्यन्दनः कवर्दिनो विसर्यो भानवागुम्भुता अने जन्नस्येष महापुरस्य निजङ्गतिः हेतुर्वेदुष्टमहस्ते भवोदवेधनः अयास्मान् विश्वलक्ष्मयक्ष्मया परिभुजा नमस्ते अश्वायुधाय नाथराय कृष्णवे उपाभ्यामुदते नमो बाहुभ्यान्तवदन्मने तन्मनो हेतिरस्मामृणक्त विश्वतः अतो हैरुसमारे अस्मिन्निहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय दुरान्तकाय त्रिकाय वराय कामाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय परमेश्वराय अनादिवाय श्रीमन्महादेवाय नमो निरञ्जवाहवे सेनान्ये दिशाञ्जवलये नमो नो वृक्षेभ्यो हरिकेशेभ्यः पशूनां बलये नमो नमः सस्मिञ्जराय देवदेवतीनां बलये नमो नमो बभ्रजाय दिव्यादिनेन्द्राणां बलये नमो नमो हरिकेशाय वेदिने वृष्टानां बलये नमो नमो भवस्य हेकेशगदां बलये नमो नमो रुद्राय स्वामिने क्षेत्राणां बलये नमो नमः सूराय हन्त्याय वनानां बलये नमो नमः रोहिणाय सबलये वृक्षाणां बलये नमो नमो मन्त्रिणे वाणिजाय गच्छानां बलये नमो नमः भुवन्तये वाणिवस्सुताय व्रलीनां बलये नमो नमः उच्चे घोषाय कन्दये कृष्णवीराय नाथे कृष्णां बलये नमः बलये नमो नमः सतुवादिनि सङ्गिने सेनानां बलये नमो नमः शङ्कराय बलये नमो नमः वन्दिने परिवन्दिने सायुधां बलये नमो नमः हे रमे बलिधरानां बलये नमो नमः शिवाभ्यो सत्नां बलये नमो नमः शिवक्षमाणकन्यरभ्यो बलये नमो नमः ऊटीनरे गिरिजनानां बलये नमो नमः नमः हारिमेश्च गोतो नमः आनन्दानेभ्यः प्रसन्नानेभ्यः यज्ञस्य वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः समभ्यो नामभ्यश्च वो नमो नमः शिष्टभ्यो धामभ्यश्च वो नमो नमः समाभ्यः समावलिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वबलिभ्यश्च वो नमः नमः आभ्यादिनेभ्यो विद्यन्तेभ्यो
गणपतिभ्यश्च वो नमो नमः गणाभ्यस्य हरेभ्यश्च वो नमो नमः वृक्षपतिभ्यश्च वो नमो नमो राजेभ्यो राजपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महत्यक्षुल्लकेभ्यश्च वो नमो नमः देवेभ्यश्च वो नमो नमः देवेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुण्यश्चेभ्यो दानेभ्यश्च वो नमो नमः ईशकृभ्यो जन्मकृभ्यश्च वो नमो नमः मृगयभ्यश्च निभ्यश्च वो नमो नमः सभ्यस्तपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च गणपतये नमो नीलग्रीवाय च नीलकण्ठाय च नमः सपत्नी नभ्यस्तकेनाय च नमः सहस्राय च नमो गिरिधाय च नीलकण्ठाय च नमो वीरस्थाय च गणपतये नमो रक्ताय च वामनाय च नमो भवाय च वन्नीये च नमो रुद्राय च रुद्राय च नमः श्रीक्रियाय च श्रीक्रियाय नमः ऊर्जाय च वस्पन्याय नमः सोदस्याय च वीर्याय च नमो ज्येष्ठाय च निष्ठाय नमः पूर्वजाय च हरणाय नमो वज्रमाय च कन्याय च वृद्ध्याय नमः सोऽभ्याय च वृद्धिर्याय नमो याम्याय च क्षेम्याय नमः पूर्वजाय च कल्याय नमः श्लोक्याय च अवधान्याय नमो वन्याय च क्षाय च नमः श्रवाय च प्रतिश्रवाय नमः आशुसेनाय च आशुसेनाय च सुरधाय च नमः शोराय च पविन्दते च नमः वर्मिणे च वरोचने च नमो बिल्विने च कवचने च नमः श्रुताय च नरेनाय च नमो दुन्दव्याय च हरण्याय च नमो कृष्णवे च प्रभुदाय नमो दोदाय च प्रहिताय नमो शङ्गिने शेषपते च नमः शेषे च वेदायुधने च नमः स्वायुधाय च सिंहने च नमः स्तुत्याय च पत्याय च नमः कार्त्याय च नेव्याय च नमः सोज्याय च नरस्याय च नमो नाट्याय च वैजन्ताय च कूप्याय च वट्याय च नमो वैशाय च परिषाय च नमः मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च सप्याय नमो वात्याय च रेश्म्याय च नमः वास्तव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः साम्बराय च अरुणाय च नमः सिंहाय च वसुपतये च नमो उग्राय च भीमाय च नमो अग्नेवलाय च नमो देवताय च नमो हनीयते च नमो वृक्षेभ्यो हरिकेनेभ्यो नमः साराय नमः शम्भवे नमः योभवे च नमः शङ्कराय च यस्कराय च नमः शिवाय च शिवतराय च अस्तीर्याय च पूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आधार्याय च राज्याय च नमः शिष्याय च हेन्याय च नमः शिखज्ञाय च प्रवाह्याय च नमः हिरण्याय च प्रवद्याय च नमः किरोन्दराय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमः गोष्ठ्याय च कृष्णाय च नमः स्तुल्याय च हेन्याय च नमः काव्याय च परेष्ठाय च नमः हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च दस्याय नमः शिष्याय च हर्याय च नमो लोभ्याय च लभ्याय च नमः पूर्ण्याय च पूर्ण्याय च नमः पर्णाय च वर्णहित्याय च नमो भगवानाय च विघ्नदे च नमः आकिलदे च प्रकिलदे च नमो भक्तिलकेभ्यो देवान् आमोहृदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वत्येभ्यो नमः निरहरेभ्यो नमः मीवत्येभ्यः द्रावेन्द्रस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां नामवतो यादे रुद्र शिवानो शिवा विश्वाः वेदते शिवा रुद्रस्य वेदते दयानो मृडलीवते इमागुं रुद्राय गवसे कवर्तिने क्षयद्वीराय प्रपरामहे वदम् ध्यानस्य वदस्ते वदे जलस्पदे विश्वमृतसङ्ग्रामे अस्मिन्ननादनो रुडानो रुद्रोदनो मयस्कृते क्षयद्वीराय नमसा विधेमते यस्यञ्जयो समनाये Maaf,
वीरान्मानोर्गमावधोरवीरविच्छन्दो नमसावदेवते आनाते गोग्नवदवोर्जट्वेक्षयस्वीरायं नमस्मै ते अस्तु रक्षाजनो अधिदेव प्रोक्षिताजनः सर्वयश्चद्विवरः श्रुतङ्गर्तदयमानं मृगन्नभीमोदहद्रमुग्रम् गुडादित्ते रुद्रस्तवानो अन्यन्ते अस्मिन्यवन्तु तेनाः परिणोद्रस्य हेतुरवृत्तोनित्वेदस्य दुर्मतिरकायोः अवस्थिरा भगवत्यस्वमेर्वस्वोदाय मृळया नीडशवशिवशिरोणस्वनाभव परमे रुचायुधन्दिराय कृत्तिम्मसारादरविनागं विप्रतागहे विविधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुणेनयो नमस्मिन्निव बन्धुलाः सहस्राणि सहस्रबाहो समहेदयः तादामीशानो भगवत्पदादीनामकाकृति सहस्राणि सहस्रयो ये रुद्रादिभूम्याम् तेनागुणाश्रयोजने वदन्मानि जन्मति अस्मिन् मध्यर्णवेऽन्तरिक्षे भवानि नीलग्रीवाश्रीगण्डाः सर्वादक्षमाचराः नीलग्रीवाश्रीगण्डादिगो रुद्रावगश्रुताः ये पिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विजयालक्कवर्तिनः ये अन्ये जमिविदन्दिवाप्ते सहस्रमयतं वाजामृत्योर्ध्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वययामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां गन्धेन्द्रो वा विशान्तकः येनान्येनाप्याय स्वाहा नमो रुद्राय विष्णवे वसुपतये मृत्युर्मे पाहि शिवोम् विष्णु सजोषसे मावर्धन्तु वाङ्गिरः जन्मैर्वाजे विरागम् वायुस्य मे प्रथमस्य मे प्रयतिश्च मे प्रयतिश्च मे धीरश्च मे क्रतुश्च मे परश्च मे श्लोकस्य मे श्रावस्य मे ऋतस्य मे ज्योतिश्च मे सुवस्य मे प्राणस्य मे पानः च मे ज्ञानस्य मे दुश्च मे चित्तं च महानीलं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षस्य मे मदं च महोयस्य मे सहस्रमायुष्य मे आत्मा च मे तनोश्च मे धर्म च मे वर्म च मे ज्ञानि च मे सानि च मे परोगुं च मे शरीराणि च मे येषं च महाधिपत्यं च मे मन्युश्च मे भावश्च मे मस्य मे मस्य मे देवा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रावूया च मे वृद्धं च मे वृद्धिश्च मे शक्तिं च मे सत्ता च मे जगश्च मे धनं च मे वशश्च मे गृहश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे कृतं च मे वित्तं च मे वेद्यं च आपोहिष्टामयो भवस्तानवोर्धेन दादना महेरणाय यक्षते यो वश्विवदवोर्धस्पस्य वाजयते अनः उददेव मातरः तस्मारङ्गमामो यक्षयाय जन्मना आपो जनयथा जनः क्षीरेण स्नपयामि ॐ तदिक्रावर्णो अकारशं विष्णो रक्षस्य भाजिनः ज्येष्ठाय नमो रुद्राय नमः
सर्वभूतमनाय नमो नमोन्मनाय नमः स्नापयामि आपोहिष्ठामयो भवस्तानवोर्जे ददातना महेरणाय यक्षते यो शिवतमोरसस्पस्य वादयतीरनः उदतीरिव मातरः तस्मादङ्गमावो यस्य क्षयाय जन्मदा आपोजनयताजनः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ शुक्रमसिद्ध्योतिरसिद्धे स्नापयामि ॐ आपोहिष्ठामयो भवस्तानवोर्जे तथातना महेरणाय यक्षते शिवतमोरसस्पस्य वादयतीरनः उदतीरिव मातरः यस्य क्षमाय जन्मतः आपोजनयताजनः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ मधुमातारुताय मनुष्यरन्ति सिन्धवः आदिवीन संजोधली शिवतमोरधस्तस्य बाधयते नः रङ्गमामवो यस्य क्षयाय जन्मदा आपोषणयताजनः मधुना स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ स्वादुः पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहमेधुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये अस्तु तदा शिवो स्नापयामि आपोहिष्ठामयो भवस्तानवोर्जे तथातना महेरणाय दक्षते शिवतमोरसस्य भाजयते हनः उदतीरिव मातरः अरङ्गमामवो यस्य क्षयाय जन्मधा आपोजनयताजनः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ याः फलिनीर्या अफलाः पुष्पायाश्च पुष्पिनीः बृहस्पति प्रदोतास्तानो मञ्जन्त्वगो असः स्नापयामि ॐ याः फलिनीर्या अफलाः पुष्पायाश्च पुष्पिनीः सुष्ठुवागुंसस्थनोभिः यदेवदेव यतं यतायुः कपिलः पूजाविश्ववेदाः स्वयेन बृहस्पतिर्ददातु नमस्ते देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अग्रं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु महानाम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः नमो वाचे याजो दिदाय जानदितोमस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो महेभ्यो मन्त्रकृष्य मन्त्रपदेभ्यो मामामृषयो मन्त्रकृतो त्वमन्तो भूयात्ममामास्तु
प्रपद्ये वायुं प्रपद्येनात्तां देवतां प्रपद्ये अस्मानमाखनं प्रपद्ये प्रजापते ब्रह्मगोदं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं मधुर्वन्तरं बृहदग्नजः पदपदाश्चर्यजावातस्वस्यास्तुते मान्दयानास्वस्यार्गस्य मानदाने प्राणापादो मृत्योर्मापादं प्राणापादो महामागच्छम् मयमेधां मयि प्रजां मयि यज्ञस्तेजो ददामयि मेधां मयि प्रजां मयि इन्द्रयं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ददातु परिवादमस्मानरिष्टेभिरस्मिनाथो भगिनीः तन्नो मित्रो वरुणो मरुदिस्मिन्नप्रदेवे उदद्यौः प्रजानस्तित्रापवधूते सभावदर्शनाः सजादिदया वृतास्मासद्यो वदानां मगुंहिस्तो नगन्धसः अहेशहस्तगीनामविदानिरत्रोणाम् कदं भवास्योदिभिः अयस्वर्णावपदे ध्वरिन्द्रं भजने साधुदयो नाथमाणाः भद्रान्तमोर्नयमूर्ध्यचक्षुर्ममुद्यस्मान् हृदयेव भद्रान् तन्नो देवी रवित्रयामो भवन्तु वेदये तयो रवित्रबन्धु नः नमवार्याणां जगन्नीश्वरगतीनां भोजागामिमे जगम्मो सुमित्राणामभोजयस्वन्तु सुमित्राः तस्मै भूया सूर्योऽस्मान् वेदयन् वयन् विष्णः महेरणाय दक्षते शिवसमोरसत्सस्य भातिरदेहनः देवमादनः पञ्चमामभोजस्य शान्ता शान्तिना शान्ता सामे शान्ता सुजगोषमयदो अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तं रुद्रगुं गमयतु ॐ शान्ता सादित्येन शान्ता धामे शान्ता सुदगुं गमयतु शान्तिरन्तरिक्षं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरः दिशा शान्तिरग्निः ब्रह्मण आवपनमसिदारिदेयं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगुं सदेवां यदहं वेदमदहं धारयामि मामद्वेदोऽधि विश्वसतो मेधामनीषे माविहताको समीची रोदस्यों नमः शिवाय सत्यप्रभवे शिवाय ईशानमूर्धाय सत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुप्ताय सत्योजातमूर्तये ॐ नमो नमः विद्यादिगुप्त्याय गोत्रे अनिधनाय सर्वविद्याधिपाय सर्वयोगाधिगताय ज्योतिरूपाय परमेश्वर प्रवाय वो अचेतनाचेतन व्योमव्यापिन् अरूपिन् प्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनाग्ने अधूमा अभस्म अनादि नाना धू ॐ भुवः ॐ स्वः ॐ महः अनिधन निधनोद्भव शिव सर्व परमात्मने महेश्वर महादेव सद्भावेश्वर महातेजः योगाधिपतये मंत्र प्रथम सर्व भवनोद्भव सर्वभूतसुखप्रद सर्वधान्यघट ब्रह्मादिपुरुष शिव अनर्चिता असंस्कृता पूर्वस्थित साक्षिं गुरु पतंग पिंग ज्ञान शब्द सूक्ष्म शिव सर्व नर्मदा ओम नमो नमः शिवाय ओम नमो नमः ओम व्योमव्यापिने दिव्यान्तरिक्षरूपाय सर्वव्यापिने प्रधानाय ओम
नमः शिवाय महादेवाय पदपदाय सर्वविघ्नविनाशनाय रौद्ररूपाय ऋग्विस्सामा धर्मेन्द्रियाय अनन्ताय अनाथाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठसंस्थिताय नित्ययोगिने ध्यानहाराय आधारधेयाय ईशानपुत्राय ईशानजगत्पतये शिवाय तत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुह्याय सत्योजातमूर्तये गुह्यादिगुह्याय गोत्रे अनिधनाय सर्वयोगाधिपतये सर्वविद्याधिरूपाय ज्योतिरूपाय परमेश्वरपराय अचेतनाचेतनाय व्योमव्यापिन् प्रथम तेजस्तेजः ज्योतिज्योति ज्योतिरूप अने अग्ने अधु अवधूम अभस्म अनादेनादे नाना नाना धू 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 ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम् अनेकानेक अनिधनानिधनोद्भव शिव सर्व सदाशिव योगाधिपतये मुञ्च मुञ्च प्रथम भव भव भावनाद्भूत भवनोद्भव सर्वभूतसुखप्रद सर्वसान्निध्यकर ब्रह्मा विष्णुरुद्र परम अनर्चिता संस्तुता पूर्वस्थिता साक्षिन् तुरु पदंग पिंग ज्ञान सप्त सूक्ष्म शिव सत्य सदाशिव ओम नमो नमः ओम क्लीं श्रीं ओम ह्लीं ग्लीं फडबडु ओम हां हां ओम द्रीं ह्रीं ह्रूं ओम ह्रूं नमः ओम आं ईं ऊं व्योमव्यापिने ओम यां रां लां वां गां शां सां हां लां क्षां क्षीं छूं क्षैं क्षौं क्षः ओम प्रशान्तपदये ओम ह्रीं स्फुर घोर प्रदड कः वन्दय घातय अघोरास्त्राय नमः। ओम नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये भगवतये नमो नमः। ग्रन्थाभिषेको अस्तु भस्माभिषेको अस्तु भक्त्याभिषेको अस्तु सत्याभिषेको अस्तु पंचामृताभिषेको अस्तु